वेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीयर्कान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाय मङ्गलाभरणाङ्गये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्वचेतसा सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् सर्वसर्वज्ञे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम् आकारतत्त्वमस्यान्तरात्मनामनुपश्यताम् अतृप्तमृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायस्य चरणौ पुंसां शरण्यत्वेन पाणिना कृपया श्रीमद्वेङ्कटेशाय मङ्गलम् दयामृतरमणीया सरङ्गैर्व शीतलैः अभागैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम् श्रद्धोषां परहे दीनां सुषमावहमूर्तये सर्वाद्विसमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातृमुनिवासवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरये मदाचार्य पुरोगमैः सर्वैश्वपूर्वये आचार्यैः सत्कृतायास्तु मङ्गलम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। महादेव्यै च विद्महे श्रीभूतज्ञै च धीमहि तन्नो